वेणुगानम् अङ्गीकृतं कार्यं समापनीयम् एव इति दृढसङ्कल्पं कृत्वा त्रिविक्रमः पुनः अपि वृक्षस्य समीपं गत्वा वृक्षे स्थितं शवम् अवतार्य स्कन्धे आरोप्य मौनं श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, भोः राजन्, सुखमयम् अन्तःपुरवासं परित्यज्य कष्टं सहमानः भवान् श्मशानम् एव अपेक्षते। एतस्मात् अहं भावयामि यत् भवतः विचित्रं मनस्तत्त्वम् अस्ति इति। महाराजः चक्रवर्ती भवेयम् इति अपेक्षां करोति यत् निर्धनः कृषिकः भूस्वामी भवितुं परिश्रमं करोति यत् तत्र असहजं किमपि नास्ति। परन्तु केचन जनाः स्वबुद्धिमत्तया देवकृपया वा अपेक्षायाः पूर्तिः यावद्भवति तावत् एव ताः अपेक्षाः दूरीकुर्वन्ति। एषः मनोभावः तेषां जडत्वं मनोवैकल्यं च द्योतयति। एतस्य उदाहरणत्वेन मोहननामकस्य कथां विस्तरेण श्रावयामि। मार्गायासस्य परिहारार्थं तां कथां श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। गोकुलपुरे मोहनः नाम कश्चित् युवकः आसीत्। सः गुरुकुले विद्याभ्यासं समाप्य गृहं प्रत्यागतवान्। तस्य पितुः मोहनः एकः एव पुत्रः। तस्य भूसम्पत्तिः अपि अधिका आसीत्। अध्ययनानन्तरं पुत्रः मम साहाय्यं करिष्यति इति पिता दिवाकरः अपेक्षां कृतवान् आसीत्। परन्तु गुरुकुलात् प्रत्यागतः मोहनः पितुः साहाय्यं किमपि न कृतवान् एव। कृषिकार्येषु सर्वथा अनासक्तिः अनादरः च आसीत् तस्य। पितुः धनं व्ययीकुर्वन् मित्रैः सह विनोदेन कालं यापयति स्म सः। पुत्रस्य एतादृशेन व्यवहारेण खिन्नः दिवाकरः मासानन्तरं मोहनम् उक्तवान्, पुत्र, आदिनं विना कार्यं भवान् किमर्थं समययापनं करोति? मम अपि वयः जातं। भवान् क्षेत्रकार्ये मम साहाय्यं करोतु इति। पितुः वचनं श्रुत्वा मोहनः, तात, कृषिकार्यं महता कष्टेन कुर्मः चेदपि किं प्रयोजनं? कृषितः प्राप्यमाणः आयः अत्यल्पः एव। ततः न आतृप्तिभोजनं कर्तुं शक्यते, न वा सर्वविधाः अपेक्षाः पूरयितुं शक्यन्ते। अतः किम् एतादृशेन जीवनेन मह्यं मासं यावत् समयं ददातु भवान्। अहम् अरण्यं गत्वा तत्र तपः करिष्यामि। तत्रत्यानां मुनीनाम् आशीर्वादं प्राप्य प्रत्यागमिष्यामि। अनन्तरं वयम् अधिकां सम्पत्तिं प्राप्य सुखेन जीवनं करिष्यामः इति उक्तवान्। गुरुकुलस्य पठनकारणतः पुत्रस्य इच्छाः अधिकाः जाताः इति चिन्तयित्वा मोहनस्य पिता दिवाकरः अनन्यगतिकः सन् तथैव भवतु इति उक्तवान्। माता तु मौनेन सर्वं सोढवती। अनन्तरदिने प्रातः मोहनः भोजनं कृत्वा मार्गे खादनार्थं काश्चन रोटिकाः वस्त्रेण बद्ध्वा स्वीकृतवान्। गृहात् प्रस्थितवान् च। सः मध्याह्नसमये अरण्ये कस्यचित् सरोवरस्य समीपं गतवान्। तदा अनिरीक्षिततया कश्चित् वानरः वृक्षात् उत्पतितवान्। तस्य हस्ते रजतरेखायुक्तः विचित्रः वेणुः आसीत्। मोहनः आश्चर्यचकितः सन् वानरं यावत् पश्यन् आसीत् तावता सः वानरः वेणुं भूमौ स्थापयित्वा रोटिकां स्वीकृत्य ततः पलायितवान्। मोहनः कोपेन वानरं दृष्ट्वा तस्य गमनानन्तरं दीर्घं निःश्वस्य भूमौ पतितं वेणुं स्वीकृतवान्। सरोवरे जलं पीत्वा अग्रे स्थितवान् च। किञ्चित् दूरं यदा गतं तदा वृद्धः कश्चित् मुनिः
तस्य पुरतः आगतवान्। सः दीर्घकेशी श्वेतश्मश्रुधारी च आसीत्। तस्य नेत्रद्वयम् अपि प्रकाशमानम् आसीत्। मोहनः तस्य कान्तियुक्तं मुखं दृष्ट्वा प्रभावितः सन् तं वृद्धं साष्टाङ्गं नमस्कृतवान्। मुनिः मोहनम् आत्मीयतया उत्थापितवान्। मोहनः किमपि वक्तुं यावत् उद्युक्तः तावता मुनिः, वत्स, अहं सर्वं जानामि। अत्रत्यानां मुनीनाम् आशीर्वादं प्राप्य भवान् स्वस्य अपेक्षाः पूरयितुम् इष्टवान् अस्ति। भवतः हस्ते स्थितः वेणुः सामान्यः नास्ति। तस्य महत्त्वम् अधिकम् अस्ति। तस्य वादनं यः करोति तं विहाय अन्ये श्रोतारः सर्वे निद्रां कुर्वन्ति। तत्र पशुपक्षिणः राक्षसाः च अन्तर्भवन्ति। अन्यम् एकं विचारं वक्तुमिच्छामि। मनुष्यस्य अपेक्षा तस्य शक्तिसामर्थ्यं बुद्धिविवेकं च अतिक्रम्य न गच्छेत्। यदि तथा भवति तर्हि सः अन्येषाम् उपहासस्य अपमानस्य च पात्रतां प्राप्नोति। भवान् जागरूकः भवतु इति उक्त्वा ततः निर्गतवान्। मोहनः सन्तोषेण ग्रामं प्रति प्रस्थितवान्। ततः सः किञ्चित् दूरं यदा गतवान् तदा कस्यचित् सिंहस्य गर्जनं श्रुतवान्। तत्र कश्चित् सिंहः हरिणस्य ग्रहणार्थं प्रयत्नं कुर्वन् आसीत्। तदा मोहनः कम्पमानः पार्श्वे एव स्थितं वृक्षम् आरूढवान्। तावती काले तेन हस्ते स्थितः वेणुः स्मृतः। अनुक्षणं सः वेणुवादनं कृतवान्। तत् श्रुत्वा सिंहः हरिणः च निद्रां कर्तुम् उद्युक्तौ। सः किञ्चित् कालं वेणुवादनं कृत्वा श्रमनिवारणार्थं क्षणं यावत् स्थगितवान्। तदा सिंहः हरिणः च जागरितौ। झटिति उत्थितः हरिणः धावनम् आरब्धवान्। धावन्तं हरिणम् अनुसृत्य सिंहः अपि अरण्यं प्रति धावितवान्। तावता एव महावटवृक्षस्य उपरिष्टात् काचित् राक्षसी आगत्य मोहनस्य पुरतः स्थितवती। तां राक्षसीं दृष्ट्वा मोहनः प्राणभयेन कम्पमानः अभवत्। तदा राक्षसी, किं भोः, मम तु महती बुभुक्षा अस्ति। भवान् वृथा कालहरणं मा करोतु। यदि भवान् शीघ्रम् अचेतनः भवति तर्हि भवन्तं खादित्वा बुभुक्षां निवारयिष्यामि इति उक्तवती। तस्याः वचने किमपि रहस्यं स्यात् इति विचिन्त्य मोहनः धैर्येण, अहम् अचेतनः न भविष्यामि चेत् भवती मां न खादिष्यति वा इति पृष्टवान्। तदा राक्षसी दीर्घं निश्वस्य, एकदा अहं कञ्चित् वृषभं खादित्वा तस्य अस्थिपञ्जरं स्वशक्त्या दूरे क्षिप्तवती। तत् कस्यचित् मुनेः आश्रमे पतितम्। तदा मुनिः कोपेन, सचेतनं यं कमपि प्राणिनं भवती खादति चेत् भवत्याः शिरः सहस्रधा भग्नं भविष्यति इति शापं दत्तवान् इति उक्तवती। अनुक्षणम् एव मोहनः स्वसमीपे स्थितं वेणुं स्मृत्वा तं वादयितुम् उद्युक्तः अभवत्। तावता राक्षसी तं वेणुम् आकृष्य, ओहो सुन्दरः वेणुः इति वदन्ती वादनम् आरब्धवती। तदा यथा वेणुनादः न श्रूयते तथा हस्तद्वयेन कर्णौ गृहीतवान् मोहनः। एतत् दृष्ट्वा राक्षसी, अवमानकरम् एतत्। अहं वेणुं वादयन्ती भवामि चेत् भवान् किमर्थं कर्णौ पिदधाति? भवान् कथं वादयति इति द्रक्ष्यामि इति वदन्ती वेणुं दूरे क्षिप्तवती। मोहनः अहं रक्षितः इति चिन्तयन् वेणुम् उन्नीय वादितवान्। तदा राक्षसी, अद्भुतम् अद्भुतम् इति उक्त्वा भूमौ पतित्वा निद्रां कृतवती। एषः एव पलायनार्थं सुसमयः इति विचिन्त्य मोहनः ततः धावितवान्। अनुक्षणम् एव जागरिता राक्षसी, भोः तिष्ठतु तिष्ठतु इति उच्चस्वरेण वदन्ती तस्य पृष्ठतः धावितवती। तदा मोहनः सुन्दरीं काचित् शिबिकां दृष्टवान्।
तां शिबिकाम् उन्नीय चत्वारः आगच्छन्तः आसन्। दशरक्षकाः अपि तत्र आसन्। तान् सर्वान् दृष्ट्वा राक्षसी अदृष्टं नाम एवं भवेत्, एकं जनम् अनुसृत्य आगतया मया अद्य खादनार्थं ये तावन्तः जनाः प्राप्ताः इति वदन्ती उच्चैः हसितवती। राक्षस्याः हासध्वनिं श्रुत्वा शिबिकायाः जवनिकाम् अपसार्य काचित् सुन्दरी शिरः बहिः प्रसारितवती। तस्याः मुखं तु बहु सुन्दरम् आसीत्। तद्दृष्ट्वा मोहनः झटिति निर्णीतवान् यत् एषा एव मया परिणीतव्या इति। राक्षसीं दृष्ट्वा सर्वे भयेन कम्पमानाः आसन्। एककाले एव एतावन्तः जनाः प्राप्ताः इति सन्तोषेण हसन्ती राक्षसी एकैकं पदं स्थापयन्ती अग्रे आगतवती। पार्श्वे एव एकः कूपः आसीत्, किन्तु राक्षसी तं कूपं न लक्षितवती एव। तत्रैव स्थितस्य कूपस्य समीपं यदा सा आगतवती, तदा मोहनः वेणुं वादितवान्। वेणोः ध्वनिं श्रुत्वा राक्षसी अद्भुतम् अद्भुतम् इति वदन्ती निद्रामत्ता सती कूपे पतितवती। तस्मिन् समये एव रक्षकाः, अश्वाः, युवतिः चेति सर्वेऽपि निद्राम् आरब्धवन्तः। मोहनः वेणुवादं स्थगितवान्। तत्क्षणमेव सर्वे निद्रातः जागरिताः इव उत्थितवन्तः। कूपे पतिता राक्षसी अपि जागरणं प्राप्य उच्चैः आक्रोशनं कृतवती। किं प्रवृत्तम् इति अजानतः रक्षकान् प्रवृत्तं सर्वं विवृतवान् मोहनः। इदानीं राक्षसी कूपात् बहिः आगन्तुं न शक्नोति। भवन्तः के? कुत्र प्रस्थितवन्तः इति पृष्टवान् च। तदा रक्षकेषु कश्चन, स्वामिन्, अस्माकम् अदृष्टम् एव तथा अस्ति। वयं सूर्यगिरिराज्यीयाः। अस्माकं पार्श्वस्थ मकरगिरिराज्यस्य महाराजः अस्माकं राज्यस्य उपरि आक्रमणं कृतवान्। सप्ताहं यावत् युद्धं प्रवृत्तम्। युद्धे अस्माकं सैनिकाः सहस्रशः मृताः। अस्माकं पराजयः निश्चितः इति ज्ञात्वा रहस्यमार्गेण अस्माकं युवराज्ञीम् आनयन्तः वयम् अत्र आगताः इति उक्तवान्। मोहनः तान् स्वपरिचयम् उक्त्वा मां भवन्तां महाराजस्य समीपं नयन्तु। तेन सह युद्धतन्त्रविषये त्वरया चर्चा करणीया अस्ति इति उक्तवान्। युवराज्ञ्याः अनुमतिं प्राप्य रक्षकाः मोहनेन सह स्वराजधानीं प्रति प्रस्थिताः। प्रातःकालाभ्यन्तरे ते राजधानीं प्राप्तवन्तः। रहस्यमार्गेण ते दुर्गां प्रविष्टवन्तः। रक्षकाः मोहनः च अन्तःपुरात् बहिः स्थितवन्तः। युवराज्ञी अन्तः गतवती। महाराजः आसने व्याकुलतया उपविष्टः आसीत्। पुत्रीं दृष्ट्वा आश्चर्यचकितस्य महाराजस्य प्रश्नात् पूर्वमेव पुत्री अरण्ये प्रवृत्तं सर्वम् उक्त्वा मोहननामकः युवकः युद्धे जेतुं मार्गं दर्शयामि इति उक्तवान् अस्ति। सः बहिः भवतः प्रतीक्षां कुर्वन् अस्ति इति उक्तवान्। सर्वं श्रुत्वा महाराजः उक्तवान्, कश्चित् सामान्यः मया सह युद्धतन्त्रविषये चर्चां कर्तुम् इच्छति। कथं युज्यते एतत्? युद्धतन्त्रविषये किं वा जानीयात् सः? कः अनुभवः तस्य? अथवा सः अन्तः आगच्छतु नाम। राक्षसीतः भवतः सर्वान् रक्षितवान् इति भवती वदति इत्यतः भाति यत् सः महावीरः एव स्यात् इति। तम् अन्तः प्रेषयतु इति। यदा मोहनः महाराजस्य पुरतः आगतवान्, तदा महाराजः संशयेन तं दृष्ट्वा भवान् युद्धतन्त्रं वदिष्यति इति अहं श्रुतवान् खलु, तत् किम् इति पृष्टवान्। राजकुमार्याः सौन्दर्येण परवशस्य मोहनस्य प्रबला इच्छा आसीत् यत् राजकुमारी एव परिणीतव्या इति। परन्तु ताम् इच्छां प्रकटीकर्तुं सः न शक्तवान्। अतः सः स्ववेणोः महत्त्वं महाराजं विवृण्वन्
महाराज, मया सूच्यमानः उपायः अनुसृतः चेत् युद्धे वयं निश्चयेन जयं प्राप्स्यामः। तस्य प्रतिफलरूपेण मम काचित् अपेक्षा भवता पूरणीया, तथा भवान् वचनं ददातु इति उक्तवान्। महाराजः क्षणकालं यावत् मौनं स्थित्वा अनन्तरं शान्तस्वरेण, मोहन, यदि मम शत्रवः पराजिताः भविष्यन्ति तर्हि भवता अहं, मम परिवारः, प्रजाः, सूर्यगिरिदेशः च रक्षिताः इव। तादृशस्य भवतः अपेक्षां निश्चयेन पूरयिष्यामि एव। तथा मम कुलदेवस्य पुरतः प्रतिज्ञां करोमि इति उक्तवान्। अनन्तरदिने यदा युद्धम् आरब्धं तदा युद्धभूमौ कस्मिंश्चित् रथे उपविष्टवान् मोहनः वेणुवादनम् आरब्धवान्। सूर्यगिरिमहाराजः, सेनाधिपतिः, अन्ये सैनिकाः च मोहनस्य पूर्वसूचनानुसारं कर्णयोः कार्पासं स्थापितवन्तः आसन्। अतः ते वेणुवादनं न श्रुतवन्तः, परन्तु मकरगिरिराजस्य तत्सेनाधिपतिः, तत्सैनिकाः च वेणुगानं श्रुत्वा परवशाः सन्तः निद्रितवन्तः। एषः एव उत्तमः समयः इति विचिन्त्य सूर्यगिरिसैन्येन शत्रुसैन्यं पराजितम्। सूर्यगिरिराजः मकरगिरिमहाराजं बद्धयित्वा कारागृहे स्थापितवान्। तस्मिन् दिने सायं मोहनस्य सम्मानसमारम्भे महाराजः, आस्थानपण्डिताः, नगरगण्याः, मन्त्रिणः च महाशूरः इति मोहनं बहुधा श्लाघितवन्तः। परन्तु कश्चित् सेनाधिपतिः मौनं सर्वं पश्यन् आसीत्। अनन्तरं महाराजः युद्धात् पूर्वं मोहनाय दत्तं वाग्दानं स्मारयन् तम् उक्तवान्। अये वीराधिवीर, भवता वयं रक्षिताः, देशश्च रक्षितः। यदि भवान् न स्यात् तर्हि प्रायः अस्माकं शोचनीया स्थितिः अभविष्यत्। अतः भवतः नितराम् उपकृताः वयम्। भवान् यत् इच्छति तत् दास्यामि। भवान् स्वस्य अपेक्षां वदतु इति। मोहनः विनयेन महाराजं नमस्कृत्य, महाराज, मां क्षाम्यतु, मम अपेक्षाम् अहं श्वः भवन्तं वदिष्यामि इति वदन् अतिथिगृहं गतवान्। अनन्तरदिने सूर्योदयात् पूर्वम् एव उत्थाय सः महत्त्वपूर्वं स्ववेणुं भञ्जयित्वा दुर्गस्य परिखायं क्षिप्त्वा स्वग्रामं प्रति प्रस्थितवान्। एवं वेतालः कथां समाप्य, भोः राजन्, मोहनः अरण्ये प्रथमवारं यदा युवराज्ञीं दृष्टवान् तदा तस्याः सौन्दर्येण परवशः सन् तां परिणेतुम् इष्टवान्। युद्धानन्तरं मम अपेक्षा पूरणीया इति उक्त्वा महाराजात् वाग्दानम् अपि स्वीकृतवान् आसीत् सः। परन्तु यदा सभायां राजा अपेक्षां वदतु इति मोहनं सूचितवान् तदा मोहनः श्वः वदिष्यामि इति उक्त्वा दुर्गम् एव त्यक्त्वा किमर्थं ग्रामं गतवान्। तावत् एव न, महत्त्वपूर्णं वेणुं भञ्जयित्वा किमपि परिखायां क्षिप्तवान् सः। अपेक्षापूरणस्य अन्तिमसमये तस्य तादृशव्यवहारस्य कारणं तस्य बुद्धिहीनता उत मानसिकदौर्बल्यम्। मम एतादृशसन्देहानाम् उत्तरं जानन् अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति अवदत्। तदा त्रिविक्रमः मुनेः आशीर्वादं प्राप्तुं यदा अरण्यं गतवान् ततः ज्ञायते यत् मोहनेन गुरुकुले अधीतया विद्यया जीवनस्य वास्तविकतां ज्ञातुं न शक्तम् इति। अरण्ये तेन मिलितः मुनिः अपि तस्य स्वभावं ज्ञात्वा एव मानवस्य अपेक्षाः तस्य शक्तिसामर्थ्यम् अतिरिच्य न भवेयुः इति जागरितवान् आसीत्। तदा एव मोहनः वेणोः महत्त्वं ज्ञातवान्। अनन्तरं सौन्दर्यवतीं युवराज्ञीं परिणेतुम् इष्टवान् मोहनः। शत्रूणां संहारात् पूर्वम् एव सः स्वापेक्षां महाराजम् उक्त्वा तस्मात् वाग्दानं स्वीकर्तुम् अशक्ष्यत्।
परन्तु मुनेः वचनं सः न विस्मृतवान् आसीत्। सभायां सर्वे महाशूरः इति यद्यपि तस्य श्लाघनं कुर्वन्तः आसन्, तथापि कश्चित् सेनाधिपतिः मौनी आसीत्। एतस्मात् मोहनेन स्वशौर्यं सामर्थ्यं च कियत् इति ज्ञातम्। मन्त्रतन्त्रेण शत्रूणां निद्रां कारयित्वा तेषां संहारः यः क्रियते सः शौर्यद्योतकः न भवति। सः युद्धधर्मः अपि न इत्यपि सः ज्ञातवान्। शौर्यविहीनः राजकुमारीं परिणेतुं सर्वथा अनर्हः इति मोहनः जानाति स्म एव। यतः यः राजकुमारीं परिणेष्यति सः एव भाविनीकाले राजा भविष्यति। राज्ञः शौर्यहीनता अशोभावः देशस्य एव हानिकारणभूता च। एतस्मात् एव कारणात् सः राजकुमारीं परिणेतुं न इष्टवान्। वेणोः सदुपयोगः यथा तथा दुरुपयोगः अपि भवितुम् अर्हति इति विचिन्त्य मोहनः वेणुं क्षिप्तवान्। अतः तस्य व्यवहारे बुद्धिहीनता मानसिकदौर्बल्यं वा न दृश्यते, तथा च सः ज्ञानी इत्यपि वक्तुं शक्यते इति उक्तवान्। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा पुनः अपि वृक्षम् आरुह्य लम्बमानः स्थितवान्।